श्री एकश्लोकी नवग्रहस्तोत्रम् आधारे प्रथमे सहस्रकिरणं तारादवं स्वाश्रये माहेयं मणिपूरकेरदिबुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे श्री एकश्लोकी नवग्रहस्तोत्रम् आधारे प्रथमे सहस्रकिरणं तारादवं स्वाश्रये माहेयं मणिपूरकेरदिबुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे श्री एकश्लोकी नवग्रहस्तोत्रम् आधारे प्रथमे सहस्रकिरणं तारादवं स्वाश्रये माहेयं मणिपूरकेरदिबुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे श्री एकश्लोकी नवग्रहस्तोत्रम् आधारे प्रथमे सहस्रकिरणं तारादवं स्वाश्रये माहेयं मणिपूरकेरदिबुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे श्री एकश्लोकी नवग्रहस्तोत्रम् आधारे प्रथमे सहस्रकिरणं तारादवं स्वाश्रये माहेयं मणिपूरकेरदिबुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे श्री एकश्लोकी नवग्रहस्तोत्रम् आधारे प्रथमे सहस्रकिरणं तारादवं स्वाश्रये माहेयं मणिपूरकेरदिबुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे श्री एकश्लोकी नवग्रहस्तोत्रम् आधारे प्रथमे सहस्रकिरणं तारादवं स्वाश्रये माहेयं मणिपूरकेरदिबुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे श्री एकश्लोकी नवग्रहस्तोत्रम् आधारे प्रथमे सहस्रकिरणं तारादवं स्वाश्रये माहेयं मणिपूरकेरदिबुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे श्री एकश्लोकी नवग्रहस्तोत्रम् आधारे प्रथमे सहस्रकिरणं तारादवं स्वाश्रये माहेयं मणिपूरकेरदिबुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे श्री एकश्लोकी नवग्रहस्तोत्रम् आधारे प्रथमे सहस्रकिरणं तारादवं स्वाश्रये माहेयं मणिपूरकेरदिबुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे श्री एकश्लोकी नवग्रहस्तोत्रम् आधारे प्रथमे सहस्रकिरणं तारादवं स्वाश्रये माहेयं मणिपूरकेरदिबुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः
पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। अथ एकश्लोकी सुन्दरकाण्डम्। यस्य श्रीहनुमाननुग्रहबलात् तीर्णाम्बुधिर्लीलया लङ्कां प्राप्य निशाम्य रामदयितां भङ्क्त्वा वनं राक्षसान् अक्षादीन् विनिहत्य वीक्ष्य दशकं दग्ध्वा पुरीं तां पुनः तीर्णाब्दैः कपिभिर्युतो यमनमत् तं रामचन्द्रं भजे। अथ एकश्लोकी सुन्दरकाण्डम्। यस्य श्रीहनुमाननुग्रहबलात् तीर्णाम्बुधिर्लीलया लङ्कां प्राप्य निशाम्य रामदयितां भङ्क्त्वा वनं राक्षसान् अक्षादीन् विनिहत्य वीक्ष्य दशकं दग्ध्वा पुरीं तां पुनः तीर्णाब्दैः कपिभिर्युतो यमनमत् तं रामचन्द्रं भजे। अथ एकश्लोकी सुन्दरकाण्डम्। यस्य श्रीहनुमाननुग्रहबलात् तीर्णाम्बुधिर्लीलया लङ्कां प्राप्य निशाम्य रामदयितां भङ्क्त्वा वनं राक्षसान् अक्षादीन् विनिहत्य वीक्ष्य दशकं दग्ध्वा पुरीं तां पुनः तीर्णाब्दैः कपिभिर्युतो यमनमत् तं रामचन्द्रं भजे। अथ एकश्लोकी सुन्दरकाण्डम्। यस्य श्रीहनुमाननुग्रहबलात् तीर्णाम्बुधिर्लीलया लङ्कां प्राप्य निशाम्य रामदयितां भङ्क्त्वा वनं राक्षसान् अक्षादीन् विनिहत्य वीक्ष्य दशकं दग्ध्वा पुरीं तां पुनः तीर्णाब्दैः कपिभिर्युतो यमनमत् तं रामचन्द्रं भजे। अथ एकश्लोकी सुन्दरकाण्डम्। यस्य श्रीहनुमाननुग्रहबलात् तीर्णाम्बुधिर्लीलया लङ्कां प्राप्य निशाम्य रामदयितां भङ्क्त्वा वनं राक्षसान् अक्षादीन् विनिहत्य वीक्ष्य दशकं दग्ध्वा पुरीं तां पुनः तीर्णाब्दैः कपिभिर्युतो यमनमत् तं रामचन्द्रं भजे। अथ एकश्लोकी सुन्दरकाण्डम्। यस्य श्रीहनुमाननुग्रहबलात् तीर्णाम्बुधिर्लीलया लङ्कां प्राप्य निशाम्य रामदयितां भङ्क्त्वा वनं राक्षसान् अक्षादीन् विनिहत्य वीक्ष्य दशकं दग्ध्वा पुरीं तां पुनः तीर्णाब्दैः कपिभिर्युतो यमनमत् तं रामचन्द्रं भजे। अथ एकश्लोकी सुन्दरकाण्डम्। यस्य श्रीहनुमाननुग्रहबलात् तीर्णाम्बुधिर्लीलया लङ्कां प्राप्य निशाम्य रामदयितां भङ्क्त्वा वनं राक्षसान् अक्षादीन् विनिहत्य वीक्ष्य दशकं दग्ध्वा पुरीं तां पुनः तीर्णाब्दैः कपिभिर्युतो यमनमत् तं रामचन्द्रं भजे। अथ एकश्लोकी सुन्दरकाण्डम्। यस्य श्रीहनुमाननुग्रहबलात् तीर्णाम्बुधिर्लीलया लङ्कां प्राप्य निशाम्य रामदयितां भङ्क्त्वा वनं राक्षसान् अक्षादीन् विनिहत्य वीक्ष्य दशकं दग्ध्वा पुरीं तां पुनः तीर्णाब्दैः कपिभिर्युतो यमनमत् तं रामचन्द्रं भजे। अथ एकश्लोकी सुन्दरकाण्डम्। यस्य श्रीहनुमाननुग्रहबलात् तीर्णाम्बुधिर्लीलया लङ्कां प्राप्य निशाम्य रामदयितां भङ्क्त्वा वनं राक्षसान्
अक्षादीन् विनिहत्य वीक्ष्य दशकं दग्ध्वा पुरीं तां पुनः तीर्णाब्दैः कपिभिर्युतो यमनमत् तं रामचन्द्रं भजे। अथ एकश्लोकी सुन्दरकाण्डम्। यस्य श्रीहनुमाननुग्रहबलात् तीर्णाम्बुधिर्लीलया लङ्कां प्राप्य निशाम्य रामदयितां भङ्क्त्वा वनं राक्षसान् अक्षादीन् विनिहत्य वीक्ष्य दशकं दग्ध्वा पुरीं तां पुनः तीर्णाब्दैः कपिभिर्युतो यमनमत् तं रामचन्द्रं भजे। अथ एकश्लोकी सुन्दरकाण्डम्। यस्य श्रीहनुमाननुग्रहबलात् तीर्णाम्बुधिर्लीलया लङ्कां प्राप्य निशाम्य रामदयितां भङ्क्त्वा वनं राक्षसान् अक्षादीन् विनिहत्य वीक्ष्य दशकं दग्ध्वा पुरीं तां पुनः तीर्णाब्दैः कपिभिर्युतो यमनमत् तं रामचन्द्रं भजे। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं
पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम् आदौ रामतपोवनादिगमनम् हत्वा मृगम् काञ्चनम् वेदेहि हरणम् जटायुमरणम् सुग्रीवसम्भाषणम् वालीनिर्दलनम् समुद्रतरणम् लङ्कापुरीदाहनम् पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्।